ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे अलब्ध्वातिशयं यस्मात् व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मै अविद्याग्रन्थिभेदिने। अस्मिन् ग्रन्थे 37तमः पृष्ठः। तत्र इह चेदं परीक्ष्यते एतद् विचारितमिति मन्ये। इयं खण्डिका विचारिता इति मन्ये। तथापि भूयोपि पठामः, अन्यथा संबंधो न प्राप्यते। इह चेदं परीक्ष्यते किं यथा प्रतिषिद्धेषु यादृच्छिकेषु च कर्मसु स्वाभाविकस्वाशयोत्थनिमित्तवशादेव इदं हितम् इदम् अहितम् इति विशेषान् परिकल्प्य मृगतृष्णिकोदकपिपासुरिव लौकिकप्रमाणप्रसिद्धान्येव साधनान्युपादाय हितप्राप्तये अहितनिरासाय च स्वयमेव प्रवर्तते निवर्तते च। तथैव अदृष्टार्थेषु काम्येषु नित्येषु च कर्मसु किं वा अन्यदेव तत्र प्रवृत्तिनिवृत्तिनिमित्तम् इति। अत्र कश्चन संशयः प्रदर्शितः। संशयः प्रायः द्विकोटिको भवति। तत्र पक्षद्वयं वर्तते। कोटिद्वयम् इत्युक्ते पक्षद्वयं वर्तते। एकः पक्षः यथा लौकिकेषु कर्मसु लौकिकेषु कर्मसु इत्युक्ते स्वाभाविकेषु कर्मसु भोजनादिषु अथवा प्रतिषिद्धेषु कर्मसु सुरापानादिषु जनः कथं प्रवर्तते इति चेत् स्वाभाविक अविद्या रागद्वेषवशात् प्रवर्तते। अविद्यावशात् रागद्वेषवशात् किंचित् शास्त्रज्ञानम् अनपेक्ष्य एतेषु कर्मसु प्रवर्तते। एवमेव शास्त्रीयेषु अपि कर्मसु स्वाभाविक रागद्वेषवशादेव प्रवर्तते वा अविद्यावशादेव प्रवर्तते वा अथवा रागद्वेषवशादेव प्रवर्तते इति एकः पक्षः। यथा लौकिकेषु कर्मसु स्वाभाविक रागद्वेषवशादेव प्रवर्तते तथैव वैदिकेष्वपि कर्मसु स्वाभाविक रागद्वेषवशादेव प्रवर्तते इति एकः पक्षः। अपरः पक्षः यथा स्वाभाविक रागद्वेषवशात् लौकिकेषु कर्मसु प्रवर्तते तथैव वैदिकेषु कर्मसु न प्रवर्तते, किन्तु सम्यग्ज्ञानपूर्वकम् एव प्रवर्तते। इत्युक्ते
शास्त्रीयेषु कर्मसु प्रवृत्त्यर्थम् अस्य जनस्य सम्यक् ज्ञानम् अपेक्षते इति। सम्यक् ज्ञानपूर्वकं कर्मसु प्रवर्तते इति अपरः पक्षः। प्रायः पूर्वपक्षः प्रथमतः उदीर्यते, किन्तु अत्र मया पूर्वपक्षः पश्चादुदीरितः, सिद्धान्तः आदावेव उक्तः। सिद्धान्तः कः इत्युक्ते शास्त्रीयेष्वपि कर्मसु अविद्यावशात् रागद्वेषवशादेव प्रवर्तते, न तु सम्यग्ज्ञानपूर्वकम् इति सिद्धान्तः। पूर्वपक्षः कः इत्युक्ते सम्यग्ज्ञानपूर्वकम् एव शास्त्रीयेषु कर्मसु प्रवर्तते इत्युक्ते शास्त्रीयेषु कर्मसु अज्ञानी न प्रवर्तते, किन्तु ज्ञानी प्रवर्तते इति तस्य अभिप्रायः, पूर्वपक्षिणः अभिप्रायः। एवं संशयः उपस्थापितः। अत्र कश्चन शिष्यः पृच्छति पठ्यतामग्रे, किञ्चातः इति। किञ्चातः यदि एवं शृणु, यदि तावत् यथावस्थित वस्तु सम्यग्ज्ञानं प्रमाणभूतं लौकिकम् आगमिकं वा प्रवृत्तिनिमित्तम् इति निश्चीयते, निवृत्तिशास्त्रञ्च नाभ्युपेयते, तदा हताः कर्मत्यागिनः भ्रान्तिविज्ञानमात्रावष्टम्भात् अलौकिकप्रमाणोपात्त कर्मानुष्ठानत्यागित्वाच्च अथ मृगतृष्णिकोदक पिपासु प्रवृत्तिनिमित्तवत् अयथावस्तु भ्रान्तिविज्ञानम् एव सर्वप्रवृत्तिनिमित्तम्, तदा वर्धामहे वयम्। हताहस्थ यूयम् इति। अत्र कश्चन मध्यस्थः पृच्छति किं चातः इति। एवं संशये कृते, एवं संशये सति विचारद्वारा कश्चन पक्षः साधीयान् इति निर्णेयः। एवं निर्णये सति, एवं विचारं कृत्वा निर्णयः क्रियते चेत्, एकः पक्षः साधीयान् इति निर्णयः क्रियते चेत् तस्य किं प्रयोजनम् इति प्रयोजनापेक्षा वर्तते। अस्य विचारस्य किं प्रयोजनम् इति। किं चातः इत्युक्ते अस्य किं प्रयोजनम् इति। यदि एवं विचार्यते अतः किं प्रयोजनम् इति।
तदा सिद्धांती ब्रूते शृणु। सिद्धांती मध्यस्थं ब्रूते शृणु। अस्य विचारस्य किं प्रयोजनम् इत्येतत् शृणु। त्वं शृणु। यदि तावत् यथावस्थितवस्तु सम्यग्ज्ञानं प्रमाणभूतं लौकिकम् आगमिकं वा, यदि आदौ पूर्वपक्षस्य विजयः भवति चेत् तस्य किं प्रयोजनं स्यात्, किं फलं स्यात् इत्येतदुच्यते। यदि पूर्वपक्षी विजयते तत्र किं फलं स्यात् इति। इत्युक्ते यदि विचारद्वारा पूर्वपक्षः साधीयानिति निर्णीयते चेत् तत्र किं फलम्। यदि तावत् यथावस्थितवस्तु सम्यग्ज्ञानं प्रमाणभूतं लौकिकम् आगमिकं वा प्रवृत्तिनिमित्तम् इति निश्चीयते। इत्युक्ते शास्त्रीयेषु कर्मसु प्रवृत्तिनिमित्तं यथावस्थितवस्तु सम्यग्ज्ञानं। यथावस्थितं वस्तु इत्युक्ते सिद्धं वस्तु। सिद्धस्य वस्तुनः सम्यग्ज्ञानम् इत्युक्ते ब्रह्मणः ज्ञानं वा। किं सत्यं, सत्यस्य यज्ञानं वर्तते तस्य तज्ज्ञानं प्रमाणभूतम् इत्युक्ते प्रामाणिकं ज्ञानं, प्रमारूपं ज्ञानं। तज्ज्ञानं लौकिकं वा स्यात् आगमिकं वा स्यात्। कस्यचिन्मते यथाभूतस्य वस्तुनः ज्ञानं लौकिकप्रमाणेन अपि प्राप्तुं शक्येत कस्यचिन्मते। अपि च कस्यचिन्मते यथाभूतस्य वस्तुनः ज्ञानम् आगमिकं भवति, शास्त्रजन्यं भवति। एतत् ज्ञानं येन केनचित् प्रमाणेन प्राप्तं सम्यग्ज्ञानं प्रवृत्तिनिमित्तम् इत्युक्ते शास्त्रीयेषु कर्मसु प्रवृत्तिनिमित्तम्। सम्यग्ज्ञानवानेव शास्त्रीयेषु कर्मसु प्रवर्तते इति निश्चीयते चेत्, एवं निश्चीयते चेत् तर्हि किं भवति इति चेत् निवृत्तिशास्त्रं न अभ्युपगम्यते। एतैः एवं निर्णयं कुर्वद्भिः निवृत्तिशास्त्रं न अभ्युपगम्यते। निवृत्तिशास्त्रम् इत्युक्ते वेदान्तशास्त्रम्। वेदान्तशास्त्रं निवृत्तिपरं भवति। लौकिकं वैदिकं च सर्वं कर्म विहाय, सर्वं कर्म परित्यज्य सर्वकर्म संन्यासपूर्वकं ज्ञानयोगानुष्ठानं वेदांतेन विहितं वर्तते। ज्ञाननिष्ठा वेदान्तवाक्यैः अवगम्यते। तस्मात् वेदान्तशास्त्रं निवृत्तिशास्त्रम्। एतैः कर्मठैः मीमांसकैः निवृत्तिशास्त्रं न अभ्युपगम्यते। ये सम्यग्ज्ञानपूर्वकं कर्मणि प्रवृत्तिर्भवति इति वदन्ति तैः निवृत्तिशास्त्रं नाभ्युपगम्यते। तदा यदि एवं निर्णयः भवति तदा हताः कर्मत्यागिनः, तदा वयं सिद्धान्तिनः कर्मत्यागिनः, अस्माभिः कर्म त्यक्तं वर्तते।
ज्ञाननिष्ठाः वयं कर्मत्यागिनो भवामः। वयं हताः इत्युक्ते वयं पराजिताः। कुतः वयं हताः? हताः इत्युक्ते नष्टाः इत्यभिप्रायः। वयं नष्टाः इत्युक्ते अस्माकं पक्षः असाधीयान् इति निश्चितो भवति। अपि च अस्माभिः कर्म त्यक्तं वर्तते, सर्वं विहितं कर्म त्यक्तं वर्तते इति कृत्वा अस्माभिः महान् अपराधः कृतो भवति। एवमपि वयं हताः, नष्टाः, नरकं गमिष्यामः इत्यभिप्रायः। भ्रान्तिविज्ञानमात्रावष्टम्भात् कुतो वयं हताः इति चेत् अस्माभिः भ्रान्तिविज्ञानावष्टम्भात् इत्युक्ते भ्रान्तिविज्ञानम् आश्रित्य, भ्रमम् आश्रित्य अस्माभिः सर्वं कर्म त्यक्तं वर्तते। कर्मत्यागः एव श्रेयान् इति विचिन्त्य, भ्रान्त्या एवं विचिन्त्य अस्माभिः कर्म त्यक्तं वर्तते इत्येतत् निश्चितं भवति। तस्मादस्माकं कर्मत्यागः भ्रान्तिज्ञानमूलकः इति कृत्वा अधर्मरूपो भवति अस्माकं कर्मत्यागः। तस्मात् अस्मादधर्मरूपात् कर्मत्यागात् वयं नरकं गमिष्यामः इति हताः भवेम इति। अलौकिक प्रमाणोपात्तकर्मानुष्ठानत्यागित्वाच्च भ्रान्तिविज्ञानमात्रावष्टम्भात् अस्माभिः भ्रान्तिविज्ञानम् आश्रित्य एवं चिन्तितं वर्तते। अपि च अलौकिक प्रमाणोपात्तकर्मानुष्ठानत्यागित्वाच्च यानि कर्माणि अलौकिक प्रमाणैः विहितानि वर्तन्ते। अलौकिक प्रमाणम् इत्युक्ते शास्त्रप्रमाणम्। शास्त्रप्रमाणेन यानि कर्माणि विहितानि सन्ति तानि कर्माणि अस्माभिः त्यक्तानि, परित्यक्तानि इति कृत्वा वयं महान्तः पापिनो भवेम इति कृत्वा वयं हताः, नष्टाः इति पूर्वपक्षे फलम्। पूर्वपक्षे फलम् इत्युक्ते यदि पूर्वपक्षः साधीयान् इति निश्चीयते तर्हि तस्य इदं फलं भवति। अस्माभिः भूयोऽपि कर्मानुष्ठानं करणीयं भवति। अथ मृगतृष्णिकोदकपिपासु प्रवृत्तिनिमित्तवत् अयथावस्तुभ्रान्तिविज्ञानम् एव सर्वप्रवृत्तिनिमित्तं तदा वर्धामहे वयं हतास्थयूयम् इति। अथ इति वैलक्षण्यम्। यदि अस्माकं पक्षः साधीयान् इति निर्णयो भवति, अस्माकं पक्षः कः? मृगतृष्णिकोदकपिपासु प्रवृत्तिनिमित्तवत्। यथा मृगतृष्णिकोदक पिपासु प्रवृत्तिः। कश्चित् पिपासुः, पिपासार्दितः यात्रिकः कश्चन, पथिकः कश्चन मृगतृष्णिकां दृष्ट्वा तत्र भ्रान्त्या उदकं वर्तते इति विचिन्त्य तद् उदकं पिपासुः तत्र धावति, तत्र प्रवर्तते, भ्रान्त्या प्रवर्तते।
अत्र किं प्रवृत्तिनिमित्तम् इत्युक्ते अज्ञानं वर्तते, अज्ञानजनिता भ्रान्तिर्वर्तते। अज्ञानं कीदृशम् अज्ञानम् इत्युक्ते अत्र ऊषरभूमिमात्रं वर्तते इति ज्ञानं नास्ति तस्य। तत्र वर्तमानस्य शुष्कायाः ऊषरभूमेः अज्ञानं वर्तते। तत्र वस्तुतः किं वर्तते? शुष्का ऊषरभूमिर्वर्तते, मरुभूमिर्वर्तते। तस्य ज्ञानम् अस्य नास्ति, तस्य अज्ञानं वर्तते। तादृशम् अज्ञानम् ईदृशं भ्रान्तिं जनयति। अत्र उदकमस्ति इति उदकभ्रान्तिर्वर्तते। उदकभ्रान्तिवशात् अस्य इच्छा भवति, रागः भवति, मया इदम् उदकं पातव्यम् इति इच्छा भवति, रागः भवति। तस्मात् भ्रान्तिजनितः रागः अस्य प्रवृत्तेः कारणं भवति, निमित्तं भवति। तथैव अत्रापि दार्ष्टान्तिके अपि अयथावस्तु भ्रान्तिविज्ञानम् एव भ्रान्त्या यत् अयथाभूतं वस्तु वर्तते। अयथाभूतं वस्तु इत्युक्ते मिथ्यावस्तु। मिथ्यावस्तुनः भ्रान्तिज्ञानम् अस्य वर्तते। मिथ्याभूतं द्वैतं सत्यम् इति तस्य भ्रान्तिर्वर्तते। तस्मात् अस्मिन् द्वैतप्रपञ्चे मया किञ्चित् प्राप्तव्यम्, अस्मिन् द्वैतप्रपञ्चे कश्चिद्विषयः मम इष्टं भवति, मदिष्टसाधनं भवति इति विचिन्त्य तत्रापि प्रवर्तते। भ्रान्तिविज्ञानम् एव सर्वप्रवृत्तिनिमित्तम् इत्युक्ते लौकिकप्रवृत्तिनिमित्तं वैदिकप्रवृत्तिनिमित्तं च तदेव भवति इति। यथा लौकिकप्रवृत्तौ भ्रान्तिज्ञानं निमित्तं भवति, तथैव शास्त्रीयप्रवृत्तौ अपि भ्रान्तिज्ञानम् एव निमित्तं भवति इति सिद्धान्तः। यदि एवं निश्चीयते इत्युक्ते यदि सिद्धान्तिनः मतं साधीयः इति निश्चीयते तर्हि हताः स्थयूयम् इति यूयं पूर्वपक्षिणः हताः इत्युक्ते यूयं पराजिताः, अस्माकमेव विजयो भवति, अस्माकमेव मतं साधीयो भवति इति अस्य विचारस्य फलं भवति। एतदर्थम् अग्रे विचारः प्रवर्तिष्यते। अत्र अग्रिमः श्लोकः। हितं सम्प्रेप्सतां मोहात् अहितं च जिहासताम् उपायान् प्राप्तिहानार्थान् शास्त्रं भासयतेऽर्कवत्।
कर्मकाण्डरूपं शास्त्रं किं करोति? किं कर्मकाण्डरूपं शास्त्रं द्वैतस्य याथात्म्यं प्रतिपादयति वा अथवा कर्मकाण्डरूपं शास्त्रम् अस्माकं कर्तृत्वं वा भोक्तृत्वं वा जनयति वा इति चेत् तथा नास्ति। वस्तुतः कर्मकाण्डः न द्वैतस्य याथात्म्यं ब्रवीति, नापि अस्माकं कर्तृत्वभोक्तृत्वादिकं जनयत्यपि। किं तर्हि कर्मकाण्डस्य प्रयोजनम्? कर्मकाण्डः किं करोति इति चेत् यस्य अज्ञानिनः स्वाभाविकी इच्छा वर्तते, मया इदम् इष्टं प्राप्तव्यम् इति अज्ञानिनः स्वाभाविकी इच्छा वर्तते। अपि च मया इदम् अनिष्टं परिहार्यम् इत्यपि तस्य इच्छा स्वाभाविकी वर्तते। तस्य इष्टप्राप्तेः अनिष्टपरिहारस्य च यानि साधनानि सन्ति, यानि लौकिकप्रमाण अगम्यानि साधनानि सन्ति, तानि साधनानि कर्मकाण्डः प्रतिपादयति, प्रकाशयति। एतावदेव कर्मकाण्डस्य प्रयोजनं, न तु कर्मकाण्डः द्वैतस्य याथात्म्यं ब्रूते, नापि कर्मकाण्डः अस्मासु रागद्वेषादीन् जनयति अपि। कर्मकाण्डः एव अस्मासु रागादीन् न जनयति। रागादयः स्वाभाविकाः सन्ति। मोहात् श्लोकः दृश्यताम्। मोहात् इत्यस्ति। मोहादित्युक्ते अज्ञानात्। अज्ञानात् हितं सम्प्रेप्सताम्। मया हितं प्राप्तव्यम्, मया इष्टं किञ्चित् प्राप्तव्यम् इति कश्चन चिन्तयति। अज्ञानी चिन्तयति। मोहादेव तथा चिन्तयति। इत्युक्ते यस्य अज्ञानं नास्ति तस्य ईदृशी चिन्ता न भवति। मया हितं प्राप्तव्यम् इति इच्छा तस्य न भवति। कुतः? यद् हितं वर्तते तत् प्राप्तमेव इति ज्ञानी जानाति, ज्ञानी अवगच्छति। तस्मात् मया हितं प्राप्तव्यम् इति इच्छा अज्ञानिनः एव भवति। तस्मात् मोहात् हितं सम्प्रेप्सताम्। अपि च मोहात् अहितं जिहासताम्। यत् अहितं वर्तते दुःखरूपं तत् मया परिहार्यम् इति अहितस्य विषये यः जिहासा वर्तते, जिहासा इत्युक्ते हातुमिच्छा, परिहर्तुम् इच्छा भवति। मया अहितं परिहार्यम्, दुःखं परिहार्यम् इति इच्छा भवति। ईदृशी इच्छा अपि मोहवशादेव भवति, अज्ञानवशादेव भवति। ज्ञानिनः मया अहितं परिहार्यम् इति इच्छा अपि न भवितुमर्हति।
कुतः इत्युक्ते आत्मनि अहितं किञ्चिन्नास्ति। मम स्वरूपम् अहितात् सदा विनिर्मुक्तम् इति ज्ञानी अवगच्छति। तस्मात् तस्य अहितपरिहारेच्छा अपि न भवति। तस्य अहितं तु पूर्वमेव परिहृतमेवास्ति। कुतः आत्मा नित्यशुद्धमुक्तस्वभावः, आत्मनि संसारो नास्ति इति कृत्वा सः जानाति किञ्चिदनिष्टं मया परिहार्यं नास्ति, स्वरूपतः एव मम अनिष्टं किञ्चिन्नास्ति इति ज्ञानी अवगच्छति। तस्मात् अनिष्टप्राप्तीच्छा अपि अज्ञानिनः एव भवति, न तु ज्ञानिनः इत्येव। मोहात् अहितं जिहासताम्। प्राप्तिहानार्थान् उपायान् इत्युक्ते इष्टप्राप्त्यर्थं ये उपायाः सन्ति, अपि च अनिष्टहानार्थं ये उपायाः सन्ति, तान् उपायान्, इष्टप्राप्त्यर्थान् उपायान्, अनिष्टपरिहारार्थम् अनिष्टहानार्थान् उपायान् शास्त्रम् अर्कवत् भासयते। शास्त्रम् अर्कवत् इत्युक्ते सूर्यवत् आदित्यवत् भासयते, प्रकाशयति। यथा अर्कः सूर्यः जगति किञ्चित् वस्तु न उत्पादयति, किन्तु जगति यद्यद् वर्तते तत्सर्वं सः प्रकाशयति। यत् पूर्वमेव जगति तिष्ठति, अन्येन केनचित् निमित्तेन तिष्ठति, तत् सर्वम् आदित्यः प्रकाशयति। इत्युक्ते आदित्यः प्रकाशनमात्रं क्रियते, आदित्यः प्रकाशनमात्रं करोति, न तु किञ्चित् वस्तु उत्पादयति। तथैव इदं कर्मकाण्डरूपं शास्त्रम् अपि विद्यमानम् एव, विद्यमानानि एव इष्टानिष्टप्राप्तिसाधनानि प्रकाशयति। न तु अस्माकं रागद्वेषादिकम् उत्पादयति, न तु अस्मान् कर्मणि प्रेरयति, कर्मणि प्रवृत्तिं न उत्पादयति इत्यभिप्रायः। अत्र व्याख्यानं पठामः। कस्तर्हि निर्णयः इत्याह। अत्र निर्णयः कः इति चेत् आह कः निर्णयः इति सिद्धान्ती ब्रूते। हितम् इति वैषयिकसुखाभावेऽपि सुषुप्ते सुखमहमस्वाप्सम् इति आत्मनः सुखरूपतया स्वानुभवसिद्धत्वात्। अत्र आत्मा सुखस्वरूपः इत्येतत् साध्यते। आत्मा सुखस्वरूपः इति कथं ज्ञातुं शक्यते अस्माभिः इति चेत् आदौ तत्र अनुभवः एव प्रमाणम्। अनुभवः इत्युक्ते प्रत्यक्षमेव तत्र प्रमाणं वर्तते। कथं सुषुप्ते सुषुप्त्यवस्थायां वैषयिकसुखाभावे अपि तत्र विषयजनितं सुखं नास्ति सुषुप्तौ, तथापि सुखमहमस्वाप्सम् इति आत्मनः सुखरूपतया स्वानुभवसिद्धत्वात्। सुप्तोत्थितः किं ब्रूते? सुखमहमस्वाप्सम् इति।
अहं सुखम् अस्वाप्सन् मया सुखा अनुभूता वर्तते इति सुप्तोत्थितस्य परामर्शो भवति। अनेन गम्यते सुषुप्तौ वैषयिकसुखाभावे अपि सुखम् अभूदिति। अत्र सुषुप्तौ अनुभूतं सुखं कुत्र आसीत्, कस्मादभूत् इति चेत् न वैषयिकं सुखं, तत्र विषया न सन्ति, तस्मात् तत् सुखम् आत्मस्वरूपभूतम् एव इत्यस्माभिर्निश्चेतुं शक्यते। तत्र आत्मनः अन्यस्य कस्यचित् अभावात् आत्मन एव तत्र विद्यमानत्वात् तत् सुखम् आत्मसुखम् एव। तस्मात् आत्मनः सुखरूपतया स्वानुभवसिद्धत्वं वर्तते। आत्मनः सुखरूपता सुषुप्तौ अनुभूता वर्तते इति आत्मनः सुखरूपत्वे अनुभवः प्रत्यक्षं प्रमाणं भवति। सौषुप्तं प्रत्यक्षं तत्र प्रमाणम्। अपि च तत्र अनुमानम् अपि वर्तते। न केवलं प्रत्यक्षं तत्र प्रमाणम्, अपि तु अनुमानमपि तत्र प्रमाणत्वेन उपस्थापयितुं शक्यते। परप्रेमास्पदत्वेन सुखरूपतानुमानात्, परप्रेमास्पदत्वेन आत्मनः परप्रेमास्पदत्वेन आत्मनः सुखरूपता अनुमीयते। तदेव पंचदश्याम् उक्तं वर्तते। पंचदश्यां प्रथमे प्रकरणे एव अस्ति, इयमात्मा परानन्दः परप्रेमास्पदं यतः मानभुवं हि भूयासम् इति प्रेमात्मनीक्ष्यते। तत्प्रेमात्मार्थमन्यत्र नैव मन्यार्थमात्मनि अतस्तत्परमन्तेन परमानन्दतात्मनः इति पंचदश्याम् आत्मनः परमानन्दत्वे परमानन्दरूपत्वे अनुमानम् उदीरितं वर्तते, युक्तिरुदीरिता वर्तते। तदेवानुमानम् अत्र सूच्यते। परप्रेमास्पदत्वेन सुखरूपतानुमानात् आत्मा परमानन्दरूपः। तत्र हेतुः परप्रेमास्पदत्वादिति। आत्मा परमानन्दरूपः परप्रेमास्पदत्वात् इति केवलव्यतिरेक्यनुमानम्। यन्नैवं तन्नैवं यथा घटः इति केवलव्यतिरेक्यनुमानं करणीयं भवति। तत्र अन्वयदृष्टान्तो नास्ति इति अनुमानात् आदौ प्रत्यक्षं प्रमाणमुक्तम् आत्मनः सुखरूपत्वे। प्रत्यक्षं प्रमाणं किं? सुषुप्तौ आत्मनः सुखरूपता प्रत्यक्षमनुभूयते इति प्रत्यक्षं प्रमाणम्। अपि च अनुमानमपि प्रमाणं भवति। अपि च तत्र आगमः अपि प्रमाणं भवति। एषोऽस्य परम आनन्दः इत्याद्यागमतश्च। एषोऽस्य परम आनन्दः इति आत्मनः आनन्दरूपता श्रुत्या उच्यते। तस्मात् आगमतश्च तस्य निरतिशयसुखाव्यतिरेकसिद्धेः आत्मा निरतिशयसुखरूपः निरतिशयसुख अव्यतिरेकसिद्धेः इत्युक्ते आत्मा कदापि निरतिशयसुखरूपतां न विजहाति।
सर्वदापि आत्मा निरतिशय सुखरूपः इत्येतत् सिद्ध्यति। एभिः त्रिभिः प्रमाणैः एवं सिद्ध्यति। प्रत्यक्षेण, अनुमानेन, आगमेन च। अजम् इदानीं किं सिद्धम् इत्युक्ते आत्मनः स्वरूपं सुखम्, आत्मा परमानन्दरूपः इत्येतत् सिद्धं भवति। अपि च अजम् अजरम् अभयं शोकान्तरम् इत्यादिभ्यश्च स्वभावत एव परिहृताशेषानर्थत्वात् आत्मा असंसारी, आत्मनि अहितं किंचिन्नास्ति इत्येतदपि आगमतः सिद्धं भवति। तत्र किं प्रमाणम् इति चेत् अजम् अजरम् अभयं शोकान्तरम् इति आगमप्रमाणम् आत्मनः अनर्थहीनत्वं ब्रूते। आत्मनः स्वरूपम् एव परिहृताशेषानर्थं भवति। आत्मनि कोऽपि अनर्थः नास्ति, स्वरूपतः एव सर्वे अनर्थाः आत्मनि परिहृताः सन्ति इत्यत्र इदं प्रमाणम्। अजम् अजरम्, आत्मा अजः अजरः, अभयम् अभयस्वरूपः, शोकान्तरम् इत्युक्ते आत्मनि शोको नास्ति, शोकविनिर्मुक्तः। एवम् आत्मनः स्वरूपं श्रुत्या प्रतिपादितं वर्तते इति कृत्वा आत्मा स्वरूपतः एव अनर्थाद् विनिर्मुक्तो भवति। तस्मात् एवम् अवगन्तुं शक्यते, आत्मनः स्वरूपभूतः आनन्दः, परमानन्दः। तस्मात् आनन्दः आत्मनः प्राप्तव्यो नास्ति। सुखम् आत्मनः प्राप्तव्यं नास्ति, सुखं प्राप्तमेव वर्तते। अपि च दुःखम् आत्मनः परिहृतमेव वर्तते इति कृत्वा परिहार्यं नास्ति। आत्मनः सुखं प्राप्तव्यं नास्ति, दुःखं परिहार्यम् अपि नास्ति। कुतः? सुखं प्राप्तमेव वर्तते, दुःखं परिहृतमेव वर्तते। एवं भूतात्मयाथात्म्यानवबोधादेव हितप्रेप्सा दुःखजिहासा च। आत्मनः प्राप्तव्यं सुखं नास्ति, परिहार्यं दुःखं नास्ति इति वस्तुस्थितिः। तस्मात् यदि कश्चन मया सुखं प्राप्तव्यम् इति मनुते तदा तत् अज्ञानादिति वक्तुं शक्यते। यः मम सुखं नास्तीति अज्ञानात् चिन्तयति सः एव सुखप्राप्त्यर्थं प्रयतेत। यः अज्ञानादेव मम दुःखं वर्तते इति चिन्तयति स एव दुःखनिवृत्त्यर्थं प्रयतेत च इत्येतदुच्यते। एवं भूतात्मयाथात्म्य अनवबोधादेव इत्युक्ते आत्मनः याथात्म्यं यद्वर्तते परमानन्दरूपं नित्यमुक्तरूपं च तस्य अनवबोधः, तस्य अज्ञानं यस्य वर्तते तस्य एव हितप्रेप्सा दुःखजिहासा च भवति। हितप्रेप्सा इत्युक्ते मया हितं प्राप्तव्यं,
इति प्राप्ति इच्छा, हितप्राप्ति इच्छा। अपि च मया दुःखं हातव्यं परिहार्यम् इति दुःखजिहासा अपि तस्यैव भवति, अज्ञानिनः एव भवति। न पुनः शास्त्रम् एव यूयं कर्तारो भोक्तारश्च युष्माकं प्राप्तव्यं परिहरणीयं च अस्ति, तस्माद् युष्माभिर्हितं प्रेप्सितव्यम् अहितं च जिहासितव्यम्, यूयं वर्णाश्रमवयोवस्था विशेषवन्तः इति कर्तृत्व भोक्तृत्वादिकम् उत्पादयति बोधयति वा। न पुनः शास्त्रमेव, शास्त्रम् एवं न ब्रूते। किं न ब्रूते? यूयं कर्तारो भोक्तारश्च इति शास्त्रं न ब्रूते। कर्तृत्वं भोक्तृत्वं च अस्माकं स्वरूपम्, अस्माकं याथात्म्यम् इति शास्त्रं न ब्रूते। अपि च युष्माकं प्राप्तव्यं परिहरणीयं च अस्ति, अस्माकं प्राप्तव्यं परिहरणीयं च वस्तुतः अस्ति इत्यपि शास्त्रं न ब्रूते। तस्माद् युष्माभिः हितं प्रेप्सितव्यं, तस्माद् युष्माभिः हितम् इत्युक्ते सुखं, प्रेप्सितव्यं प्राप्तुम् एष्टव्यम्, अपि च अहितं च जिहासितव्यं, युष्माभिः अहितपरिहारार्थम् इच्छा करणीया, सुखप्राप्त्यर्थम् इच्छा करणीया, अहितनिवृत्त्यर्थं युष्माभिरिच्छा करणीया। यूयं वर्णाश्रमवयोवस्था विशेषवन्तः इत्युक्ते वर्णाश्रमादयः अस्माकं वास्तवं स्वरूपम् इत्येतदपि शास्त्रं न ब्रूते। इति कर्तृत्वभोक्तृत्वादिकम् उत्पादयति बोधयति वा शास्त्रम्। शास्त्रम् अस्माकं कर्तृत्वभोक्तृत्वादिकं न उत्पादयति, अपि च न बोधयत्यपि। तव कर्तृत्वं भोक्तृत्वं च वास्तवम् अस्ति, वस्तुतः भवान् कर्ता भोक्ता वा अस्ति इति शास्त्रं न ब्रूते। वस्तुतः कर्मकाण्डः अस्माकं कर्तृत्वस्य भोक्तृत्वस्य वा याथात्म्यम् अधिकृत्य कर्मकाण्डः तूष्णीं तिष्ठति। भवान् कर्ता वा न वा, भवतः कर्तृत्वं वास्तवं वा न वा इति कर्मकाण्डो न ब्रूते। किन्तु अज्ञानवशात् वयं आत्मानं कर्तारं मन्यामहे। तस्मादस्माकं मया इदं करणीयम् इदं न करणीयम् इति अस्माकं बुद्धिर्भवति। एवं सति शास्त्रम् अस्मदिष्टसाधनं किं भवति, अस्मदनिष्टसाधनं किं भवति इत्येतद् ब्रूते। किन्तु स्वयमेव वर्णाश्रम अवस्थाविशेषाणां पुरुषाणां स्वयमेव प्रेप्सितस्य जिहासितस्य च अहितस्य प्राप्तये परिहाराय च साधनं जिज्ञासमानानाम् इदं च साधनम् इति साध्यसाधनसम्बन्धमात्रं यथावस्थितम् अर्कवत् प्रवृत्तिनिवृत्तिहेतु तत्सत्यत्वादौ अनुदासीनतया प्रकाशयति इत्यर्थः। कर्मकाण्डरूपं शास्त्रं किं करोति इति चेत्, किन्तु स्वयमेव अध्यारोपितकर्तृत्व वर्णाश्रम अवस्थाविशेषाणां
अस्माभिः कर्तृत्वं भोक्तृत्वं वर्णादयः अवस्थाः इत्यादिकं सर्वम् अस्माभिः स्वयमेव अध्यारोपितं वर्तते। अहं मनुष्यः, अहं कर्ता, अहं भोक्ता इत्येतत् सर्वम् अस्माभिः स्वयमेव अध्यस्तं वर्तते अज्ञानवशात्, न तु शास्त्रेण अध्यस्तम्। शास्त्रेण एतत् सर्वं न कृतम्, अस्माभिः स्वयमेव अध्यस्तं वर्तते। एवम् अभिमानः अस्माभिः स्वयमेव कृतो वर्तते। तत्र अस्माकम् अज्ञानमेव कारणं, न तु शास्त्रम्। तादृशानां पुरुषाणां ये स्वयमेव आत्मानं कर्तारं भोक्तारं च मन्वते, तादृशानां पुरुषाणां स्वयमेव प्रेप्सितस्य जिहासितस्य च, अपि च तेषां प्रेप्सा इत्युक्ते प्राप्तीच्छा, मया इदं प्राप्तव्यम् इति इच्छा अपि तेषां स्वाभाविकी भवति। सा अपि न शास्त्रेण कृता। अपि च जिहासा च, मया इदं त्यक्तव्यम्, इदमनिष्टं मया परिहरणीयम् इति इच्छा अपि स्वाभाविकी वर्तते। किन्तु यत् इष्टं यत् जिहासितं तस्य प्राप्तये परिहाराय च यः विषयः अस्माकम् इष्टः, अस्माभिः प्रेप्सितः, प्राप्तुमिष्टः, अपि च यः विषयः अस्माभिः परिहरणीयः, परिहर्तुमिष्टः, तादृशस्य विषयस्य प्राप्तये परिहाराय च इत्युक्ते इष्टस्य प्राप्तये अनिष्टस्य परिहाराय च साधनं जिज्ञासमानानां, तस्य साधनस्य जिज्ञासा अपि अस्माकं स्वाभाविकी वर्तते। एतस्य साधनं किं भवितुमर्हति इति, मया अधिकं धनं प्राप्तव्यं, तस्य किं साधनं भवितुमर्हति इति साधनस्य जिज्ञासा अस्माकं स्वाभाविकी वर्तते। तदा कर्मकाण्डः किं ब्रूते, शास्त्रं किं ब्रूते इति चेत् इदं च साधनम् इति, इदं तव इष्टसाधनम्, यदि त्वम् एतत् इच्छसि तर्हि तस्य इष्टस्य फलस्य साध्यस्य इदं साधनं भवितुमर्हति इति साध्यसाधनसम्बन्धमात्रं यथावस्थितम् इत्युक्ते अयं साध्यसाधनसम्बन्धः अस्मिन् जगति पूर्वमेव वर्तते। सः साध्यसाधनसम्बन्धोऽपि शास्त्रेण नूतनतया न क्रियते, सोऽपि पूर्वमेव वर्तते। साध्यसाधनसम्बन्धमात्रम् अर्कवत्, यथा अर्कः जगति सर्वं प्रकाशयति, पूर्वं विद्यमानमेव प्रकाशयति, अपि च अयम् अर्कः त्वम् इदं कुरु, इदं मा कुरु इति अस्मान्न ब्रूते। इदं त्वया करणीयम्, इदं त्वया न करणीयम् इति अस्मासु प्रवृत्तिं वा निवृत्तिं वा अर्को न जनयति। अर्कः केवलं जगत् प्रकाशयत्येव। तथैव प्रवृत्तिनिवृत्तिहेतु तत्सत्यत्वादौ उदासीनतया इदं शास्त्रं, कर्मकाण्डरूपं शास्त्रम् अपि प्रवृत्तिनिवृत्तिहेतौ वा तत्सत्यत्वादौ वा उदासीनं भवति। तत् प्रवृत्तिः सत्या वा मिथ्या वा, कर्तृत्वं सत्यं वा मिथ्या वा, अस्माभिः इष्यमाणः विषयः सत्यो वा मिथ्या वा इत्यत्र कर्मकाण्डः उदासीनो तिष्ठति।
तत्र मौनम् अनुतिष्ठति, केवलं प्रकाशयति। यत् इष्टसाधनं भवति अथवा यत् अनिष्टपरिहारस्य साधनं भवति तत् केवलम् अस्मान् ज्ञापयति, ज्ञापयत्येव केवलं। तस्मादेव सिद्धान्तिभिरुच्यते, वेदान्ते अस्माभिरुच्यते, वस्तुतः कदाचित् अस्माभिरेवं चिन्त्यते कर्मकाण्डः विधिनिषेधरूपः इति अस्माभिरुच्यते, किन्तु वस्तुतः कर्मकाण्डः अपि ज्ञापकः एव भवति। ये विधयः सन्ति, यानि विधिवाक्यानि सन्ति, यानि निषेधवाक्यानि सन्ति, तान्यपि ज्ञापकरूपाण्येव भवन्ति, न तु कारकाणि। तस्मादेव उच्यते ज्ञापकं शास्त्रं न तु कारकम् इति। सर्वमपि शास्त्रं ज्ञापकमेव भवति। यदि तच्छास्त्रं विधिनिषेधरूपं भवति तर्हि केवलम् इष्टप्राप्तिसाधनं ज्ञापयति, अनिष्टनिवृत्तेः साधनं ज्ञापयति। इष्टप्राप्तिसाधनं ज्ञापयति, अनिष्टनिवृत्तिसाधनं ज्ञापयति, न तु अस्माकं कर्तृत्वं वा इच्छां वा जनयति। तस्मात् शास्त्रं ज्ञापकमात्रं भवति, न तु कारकम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।